श्रीविष्णुस्तोत्रम्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः, दामोदरो दीनबन्धुरादिदेवोदिते स्तुतः। पुण्डरीकः परानन्द परमात्मा परात्परा, परशुधारी विश्वात्मा कृष्ण कलिमलापः। कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः, हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः, वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः, वैकुण्ठवासी वसुमान धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृताङ्गवरः, सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः, कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः, जानकी वल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा, शेषशायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मुकुन्द मोहनाशनः, दैत्यारी पुण्डरीकाक्षो यच्युतो मधुसूदनः। सोमसूर्याग्निनयनो नरसिंहो भक्तवत्सलः, नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभु। हयग्रीवो जितरिपो रूपेन्द्रो रुक्मणीपतिः, सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। सौम्यः सौम्यप्रदस्त्रष्टा विश्वक्षेनो जनार्दनः, यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः, इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं। सर्वपापहरं पुण्यं दिव्योरतुलतेजसः, दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं, प्रातरुत्थाय विप्रेन्दा पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशय सिद्धिमाप्नुयात्, तस्य नश्यतिं विपदा नाशय सिद्धिमाप्नुयात्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः, दामोदरो दीनबन्धुरादिदेवोदिते स्तुतः। पुण्डरीकः परानन्द परमात्मा परात्परा, परशुधारी विश्वात्मा कृष्ण कलिमलापः। कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः, हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः। हृषीकेशो प्रमेयात्मा वराहो धरणीधरः, वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः, वैकुण्ठवासी वसुमान धनदो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृताङ्गवरः, सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः, कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः, जानकी वल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा, शेषशायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मुकुन्द मोहनाशनः, दैत्यारी पुण्डरीकाक्षो
यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नरसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभु हयग्रीवो जितरिपु रूपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदस्त्रष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्दा पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशय सिद्धिमाप्नुयात् तस्य नश्यतिं विपदा नाशय सिद्धिमाप्नुयात् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदिते स्तुतः पुण्डरीकः परानन्द परमात्मा परात्परः परशुधारी विश्वात्मा कृष्ण कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताङ्गवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्द मोहनाशनः दैत्यारी पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नरसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभु हयग्रीवो जितरिपु रूपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदस्त्रष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्दा पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशय सिद्धिमाप्नुयात् तस्य नश्यतिं विपदा नाशय सिद्धिमाप्नुयात् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदिते स्तुतः पुण्डरीकः परानन्द परमात्मा परात्परः परशुधारी विश्वात्मा कृष्ण कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः
हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताङ्वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्द मोहनाशनः दैत्यारी पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नरसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभु हयग्रीवो जितरिपो रूपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदस्त्रष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्दा पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशय सिद्धिमाप्नुयात् तस्य नश्यतिं विपदा नाशय सिद्धिमाप्नुयात् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदिते स्तुतः पुण्डरीकः परानन्द परमात्मा परात्परा परशुधारी विश्वात्मा कृष्ण कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताङ्वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्द मोहनाशनः दैत्यारी पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नरसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभु हयग्रीवो जितरिपो रूपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदस्त्रष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः
रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्दा पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशय सिद्धिमाप्नुयात् तस्य नश्यतिं विपदा नाशय सिद्धिमाप्नुयात्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदिते स्तुतः पुण्डरीकः परानन्द परमात्मा परात्परा परशुधारी विश्वात्मा कृष्ण कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताङ्गवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्द मोहनाशनः दैत्यारी पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नरसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभु हयग्रीवो जितरिपु रूपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदस्त्रष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्दा पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशय सिद्धिमाप्नुयात् तस्य नश्यतिं विपदा नाशय सिद्धिमाप्नुयात्। विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदिते स्तुतः पुण्डरीकः परानन्द परमात्मा परात्परा परशुधारी विश्वात्मा कृष्ण कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताङ्गवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः
कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्द मोहनाशनः दैत्यारी पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नरसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभु हयग्रीवो जितरिपु रूपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदस्त्रष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्दा पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशय सिद्धिमाप्नुयात् तस्य नश्यतिं विपदा नाशय सिद्धिमाप्नुयात् विष्णुर्जिष्णुर्वषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदिते स्तुतः पुण्डरीकः परानन्द परमात्मा परात्परा परशुधारी विश्वात्मा कृष्ण कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताङ्गवरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धितनया वल्लभस्तथा शेषसायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मुकुन्द मोहनाशनः दैत्यारी पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नरसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो वरदेवो जगत्प्रभु हयग्रीवो जितरिपु रूपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदस्त्रष्टा विश्वक्षेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं दिव्योरतुलतेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्दा पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशय सिद्धिमाप्नुयात् तस्य नश्यतिं विपदा नाशय सिद्धिमाप्नुयात्